इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका साधना शर्मा। आदौ मुख्याः वार्ताः। प्रधानमन्त्रिणा नरेन्द्र मोदिना उक्तं यत् भारतीय लोकतन्त्रस्य व्यापकता गुरूणां शिक्षायां साहिबजादानां बलिदाने देशस्य एकतायाः मूलमन्त्रे च आधृता वर्तते। राष्ट्रपतिः द्रौपदी मुर्मू वर्यया वीरबालदिवसस्यावसरे असाधारण उपलब्धिलब्धेभ्यः 17 बालेभ्यः प्रधानमन्त्री राष्ट्रिय बाल पुरस्काराः प्रदत्ताः। निर्वाचन आयोगेन उक्तं यत् 44तमे लोकसभा निर्वाचने 64.64 कोटिमतानां मतदानं जातम्। ऋतुविभागेन आगामिनोः दिवसयोः वायव्य दिशि मध्यभारते च गर्जनेन सह मन्दतः मध्यमवृष्टेः हिमवृष्टेश्च अनुमानं प्रकटितम्। अपि च क्रिकेट क्रीडायां बॉर्डर गवास्कर ट्रॉफी क्रीडायाः चतुर्थनिकषस्य प्रथमदिवसस्य क्रीडायाः समापनात् प्राक् ऑस्ट्रेलिया देशेन 6 क्रीडकेषु 11,300 धावनाङ्काः अर्जिताः। इदानीं वार्ताः विस्तरेण। प्रधानमन्त्रिणा नरेन्द्र मोदिना उक्तं यत् भारतीय लोकतन्त्रस्य व्यापकता गुरूणां शिक्षायां साहिबजादानां बलिदाने देशस्य एकतायाः मूलमन्त्रे आधृता वर्तते। अद्य नवदिल्ल्यां भारतमण्डपम् इत्यत्र वीरबालदिवस समारोहं सम्बोधयन् प्रधानमन्त्री उक्तवान् गुरूणां परम्पराभिः वयं शिक्षिताः यत् सर्वे समानेन आदरेण दृष्ट्या द्रष्टव्या इति। राष्ट्रस्य संविधानम् अपि अस्मान् तथैव शिक्षयति। प्रधानमन्त्री उक्तवान् यत् वीर साहिबजादानां जीवनम् अस्मान् शिक्षयति यत् देशस्य अखण्डतया सह विचारधारया समम् अपि शैथिल्यताम् आनेतुं न शक्यते। वीर बाल दिवस का ये वर्ष और भी खास है। ये वर्ष भारतीय गणतंत्र की स्थापना का, हमारे संविधान का 75वां वर्ष है। इस 75वें वर्ष में देश का हर नागरिक वीर साहिबजादों से राष्ट्र की एकता, अखंडता के लिए काम करने की प्रेरणा ले रहा है। आज भारत जिस सशक्त लोकतंत्र पर गर्व करता है, उसकी नींव में साहिबजादों की वीरता है। श्री मोदिना उक्तं यत् देशस्य संविधानं राष्ट्रस्य सम्प्रभुता एकतयोः सर्वोच्चं स्थानमस्ति इति शिक्षयति। प्रधानमन्त्रिणा उक्तं यत् साहिबजादा जोरावर सिंहः, साहिबजादा फतेह सिंहश्च अतीव लघुतरौ आस्ताम्, परं तयोः वीरता आकाशात् अपि उन्नततमम् आसीत्। संविधान में सिखाता है कि देश में कोई भी छोटा बड़ा नहीं है, और ये नीति, ये प्रेरणा हमारे गुरुओं के सर्वदा भला के उस मंत्र को भी सिखाती है, जिसमें सभी के समान कल्याण की बात कही गई है। गुरु परंपरा ने हमें सभी को एक समान भाव से देखना सिखाया है, और संविधान भी हमें इसी विचार की प्रेरणा देता है। अवसरेऽस्मिन् प्रधानमन्त्रिणा सुपोषित ग्राम पंचायत अभियानस्य शुभारम्भः अपि कृतः। बालानां पोषणं, समग्रं कल्याणं च सुदृढं कर्तुं सुपोषित ग्राम पंचायत अभियानं प्रारब्धम्। अस्य अभियानस्य उद्देश्यं पोषण सम्बद्ध सेवानां कार्यान्वयनं सुदृढं कर्तुमस्ति। अपि च अस्मिन् कार्ये जनानां सहभागिता सुनिश्चित्य पोषणव्यवस्थायाः सुदृढीकरणं च अस्ति। प्रायः 350 बालाः प्रधानमन्त्रिणा राष्ट्रिय बाल पुरस्कारेण पुरस्कृताः बालकाश्च अन्यैः गणमान्यैः जनैः सह कार्यक्रमे भागं गृहीतवन्तः।
प्रधानमन्त्रिणा नरेन्द्र मोदिना श्वः 58 लक्षसंख्यकाः स्वामित्व सम्पत्ति चिट्टिकाः वितरिष्यन्ते। अस्मद्वार्ताहरेण प्रोक्तं यत् अवसरेऽस्मिन् 10 राज्येभ्यः 2 केन्द्रशासितप्रदेशाभ्यां च प्रायः 50,000 ग्रामेषु चलचित्रीय सम्मेलनमाध्यमेन स्वामित्व सम्पत्ति चिट्टिकाः प्रदास्यन्ते। राष्ट्रपति पदासीनया द्रौपदी मुर्मुवर्यया वीर बाल दिवसस्य अवसरे नवदिल्ल्याम् असाधारण उपलब्धि लब्धेभ्यः 17 बालेभ्यः प्रधानमन्त्री राष्ट्रिय बाल पुरस्काराः प्रदत्ताः। एतेभ्यः बालेभ्यः कला संस्कृत्यै, वीरतायै, नवाचाराय, विज्ञान प्रौद्योगिक्यै, सामाजिक सेवायै, क्रीडायै, पर्यावरणस्य क्षेत्रे विशिष्ट योगदानाय च सम्मानानि प्रदत्तानि। अवसरेऽस्मिन् राष्ट्रपतिना साहिबजादानां वीरता बलिदाने प्रणम्य उक्तं यत् दिवसोऽयं गुरु गोविन्द सिंहस्य पुत्राणां बलिदान पराक्रमयोः सम्मानस्य वर्तते। राष्ट्रपति पुरस्कार प्राप्तवद्भ्यः बालेभ्यः वर्धापयन्ती उक्तवती यत् एतेषाम् उपलब्धयः देशस्य सर्वान् नागरिकान् प्रेरयिष्यन्ति। अपने देश के बच्चों के लिए आदर्श प्रस्तुत किए। किसी ने अपनी जान जोखिम से डालकर बहादुरी के साथ लोगों की जान बचाई। किसी ने मेडिकल कंडीशन के बावजूद दिव्यांगजनों की सहायता के लिए कार्य किए हैं। किसी ने खेल कूद अथवा कला के क्षेत्र में असाधारण योगदान दिया है, तो किसी ने देश प्रेम का आदर्श प्रस्तुत किया है। देश प्रेम की भावना ही बच्चों को और राष्ट्र हित के लिए समर्पित होने के मार्ग पर ले जाती है। संस्कृत वार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। समम् एव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन AIR चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। निर्वाचन आयोगेन उक्तं यत् 44तमे वर्षे लोकसभा निर्वाचने 64.64 कोटिमतानां मतदानं जातम्। महिला मतसंख्या 8.65 अभवत्। उपराष्ट्रपतिः जगदीप धनखडः श्वः जम्मूकश्मीरे भ्रमणं करिष्यति। तत्र जम्मूस्थ श्री माता वैष्णोदेवी विश्वविद्यालयस्य 10मे दीक्षान्त समारोहे मुख्यातिथिरूपेण भागं स्वीकरिष्यति। प्रधानमन्त्री नरेन्द्र मोदी प्रख्यातस्य लेखकस्य MT वासुदेवन नायर निधनं प्रकटितवान्। एकस्मिन् जनसम्पर्क पटले श्री मोदी उक्तवान् यत् MT वासुदेवन नायरः मलयालम चलच्चित्रस्य साहित्यस्य च सर्वाधिकः सम्मानितः जनः आसीत्। ऋतुविभागेन आगामिनोः दिवसयोः वायव्य दिशि मध्यभारते च गर्जनेन सह मन्दतः मध्यमवृष्टेः हिमवृष्टेश्च अनुमानं प्रकटितम्। भारतं 4.2000 वर्षे दक्षिण भारत तटे आगतस्य सुनामी इत्यस्य 20 वर्षे पीडितेभ्यः भारतं श्रद्धाञ्जलिम् अर्पयति। 4.2000 वर्षस्य दिसम्बर मासस्य 26 दिनाङ्के दक्षिण भारतस्य तटे आगतस्य सुनामी प्रकोपस्य अद्य 20 वर्षाणि प्रपूरितानि। क्रिकेट क्रीडायां मेलबर्न नगरे बॉर्डर गावस्कर ट्रॉफी क्रीडायाः चतुर्थनिकषस्य प्रथमदिवसस्य क्रीडायाः समापनात् प्राक् ऑस्ट्रेलिया देशेन 6 क्रीडकेषु 11,300 धावनाङ्काः अर्जिताः। मेलबर्न नगरे बॉर्डर गावस्कर ट्रॉफी क्रीडायाः चतुर्थ टेस्ट क्रीडायाः प्रथमदिने ऑस्ट्रेलिया देशः 6 क्रीडकेषु 11,300 धावनाङ्कान् अर्जितवान्। इति वार्ताः।